हरिचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्री महादेव शंभो। अथ प्रथमोऽध्यायः। हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजा निगर्भधमा त्वं जासि गर्भधम् गायत्री त्रिष्टुप जगत्यानुष्टुप पंक्त्या सह बृहत् स्नेहा ककुपसूचिभिः सम्यन्तु द्वा द्विपदाजाश्च तुक्पदास्त्रिपदाजाश्च खटपदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः सम्यन्तु द्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वालेभिरे रथयो नरस्मिन् जज्जाग्रतो दूरमुदति दैवन्तादुसुप्तस्य तथैवेति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथे क्षुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोत्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मानुख्याने नीयते सुभिर्वाजिन इव हृत्प्रतिष्ठन् जदजिरन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। अथ द्वितीयोऽध्यायः। हरिः ओम सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपाद स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदत्पुरुषः
पुनः ततो भिक्वं व्यक्रामतशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यारिच्यत पश्चात् भूमिमतो पुरः तस्माद्यज्ञात् सर्वभूताः संभृतं प्रेखदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचोभयादतः गावो हजग्निरे तस्माज्जाता अजावयः तं जज्ञं बर्हिः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त सात्यारिखयश्च ये जतपुरुखं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैस्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखात् अग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्ध्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् जदपुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इदमः सारद्धविः सप्तास्यासन् परिधाय स्त्रीः सप्त समिधः कृताः देवा जद्यग्नन्तन्वाना अवदनन् पुरुखं पशुम् जग्नेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथ्वीरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधदु प्रमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधापि जायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्नतस्त्रिभुवनानि विश्वा जो देवेभ्य आदपति जो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं
ब्राह्म्यं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनोऽप्यातम् इक्षणन्निखाणामुम्मयिखाण सर्वलोकं मयिखाण। अथ तृतीयोऽध्यायः। हरिः ॐ आसुः सिसानो बृखवो न भीमो घनाघनः क्षोभणस्य रेखणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत साकमिन्द्रः संक्रन्दनेना निमिखेन जिह्णोना जुत्कारेण दुश्चवनेन धिक्णोना तदिन्द्रेण जयत तत्साहत्वञ्जुधो नर इखुहस्तेन विखणा स इखुहस्तेः स निखङ्गिभिर्वशी सगुंसृष्टा स युध इन्द्रो गणेन सगुंसृष्ट जित्सो मपापाहुसर्ध्युग्रदन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रान् अपबाधमानः प्रभञ्जन्सेनाः प्रमृणोजुधा जयन्नस्माकमेध्यवितारथानाम् बलविज्ञायस्थवीरः प्रवीरः सहस्वान् बाजी सहमान उग्रः अभिवीरो अभिसुत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोविता गोत्रवेदं गोविदं वज्रबाहुं जयन्तमज्जं प्रणमन्तमोजसा इमगुं सजाता अनुवीरयत्वमिन्द्रगुं सखायो अनुसगुं रभद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रीतनाखादित्योऽस्माकगुंसेना अवतु प्रयतुषु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं सर्ध उग्रम् महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नान् युधान्युतसत्त्वनां मामकानां मनागुंसे उद्वत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तुघोषाः अस्माकमिन्द्रः सम्रते खुध्वजे ख्वस्माकं जाइखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणाङ्गन्यप्यवे परेहि अभिप्रेय
हि निर्दह हृत्सु शोकैरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापतसरब्बे ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्धस्व मामिखान् कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः सर्मजच्छतु उग्रावः सन्तु बाहवो नाधिक्ष्या जथा सथा असौ जासेना मरुतः परेखामभ्येति न ओजसा स्पर्धमाना ताङ्गुहततमसा पव्रतेन जथामि अन्यो अन्यन्न जानन जत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजच्छतु विश्वाः सर्मजच्छतु मर्माणि ते बर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्बरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। अथ चतुर्थोऽध्यायः। हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधज्ञपतावविनुतम् बातजूतो जो अभिरक्षति तमना प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जातवेदसं देवन् वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भूरण्यन्तं जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रक्नथायं वेनश्चित्रं देवानाम् तं प्रक्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बरेहि खदगुं स्वर्विदं प्रतिचीनं व्रजनन्दो हसे धुनिमासुञ्जयन्तमनुयासु वर्धसे अयं वेनश्चोदयत् प्रश्निगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदथे सुषस्ति विश्वानरः सविता देव एतु अपि जथा जुवानो मत्सथानो विश्वं जगदभिपितवे मणिका जदज्ञकच्चवृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे तारणिर्विश्वदर्शतो ज्योतिकृदसि सूर्य विश्वमाभासि रोचनम्
तत्सूर्यस्य देवत्वं तन्माहित्वं मधिया कर्तोर्विततगुं संजभार जदेदयुक्ता हरितः सधस्थादाद्रात्रिवासस्तनुते सीमस्मे तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृश्यदस्य पाजः कृष्णमन्यद्धरिताः संभरन्ति बलमहाम् असि सूर्यबलादित्यमहाम् असि महस्ते सतो महिमापनस्य तेद्धा देवमहाम् असि बटसूर्यस्रवसा महाम् असि सत्रा देवमहाम् असि मह्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अध्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवध्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेना देवो जाति भुवनानि पश्यन्। अथ पंचमोऽध्यायः। ओम भू ओम भुवः ओम स्वः हरिः ओम नमस्ते रुद्रमन्यव उतो त इखवे नमः बाहुव्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभ्यर्घ्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असता अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखक अहिश्च सर्वान् जम्भयन्त सर्वाश्च जातु धान्योद्धराचिः परासुवा असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जेच्चेन गुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसोऽप्येखां हेड इमहे असौ जो बसर्वति नीलग्रीवो विलोहितः उतेनं गोपा अदृश्रन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम् जाश्च ते हस्त इखवः
पराता भगवो बप विजयन्धनुः कपर्दिनो विशल्यो बाणमाम् उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गदिः जाते हेतिर्मिधुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इखुधिस्तवारे अस्मन्निधेहितम् अवतत्यध्वनुष्ट्वगुं सहस्राक्षसते खुधे निषीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिक्ष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधिः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरानुत्रभामिनो बधिरे हविखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सख्विञ्जराय त्वखीमते पथीनां पतये नमो नमो हरिकेशाय पवितिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोखाय क्रन्दयते पतीनां पतये नमो नमः कृत्स्नाय तया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिन आप्याधिनीनां पतये नमो नमो निखङ्गिने ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिन इखुधिमते तस्कराणां पतये नमो नमः
श्रीकाइभ्यो जिघागुंसद्भ्यो मुखणतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चारद्भ्यो विकृन्तानां पतये नमः नम ऊक्ष्णे क्षीणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वा इभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो शद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आप्याधीनेभ्यो विविध्यन्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमो नमः छत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शीतिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीढुष्टमाय चेखुमते च नमो ऋष्वाय च वामनाय च नमो बृहते च वर्खीयसे च नमो वृद्धाय च सवृद्धे च नमोज्ञाय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो
जज्ञाय च बुद्धिन्याय च नमः सोऽभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वजाय च खल्याय च नमो बन्याय च कक्षाय च नमः श्रवाय च प्रतिसर्वाय च नमः आसुखेणाय चासुरथाय च नमः सूराय चावभेदिने च नमो पिल्मिने च कवचिने च नमो बर्मिणे च बरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धिक्णवे च प्रमृषाय च नमो निखङ्गिने चेखुधिमते च नमस्ते क्षणे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय चावट्याय च नमो विध्रियाय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय चावर्ख्याय च नमो वात्याय च रेम्याय च नमो वास्तपाय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोद्भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय चावार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सख्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः केगुंशिलाय च क्षरणाय च नमः कपर्दिने च पुलस्ताये च नमः इरण्याय च प्रपथ्याय च नमो ब्रिजाय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुक्याय च हरित्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय
च लोप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय चाभिघ्नते च नमः आखीदते च प्रखीदते च नमः इखुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः कीरिकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्वतकेभ्यो नमो विक्षीणतकेभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता आसां प्रजानामेकां पशूनां मा भेर्मारोङ्गोचनः किञ्चनाममता इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समसद्विपते चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्नातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा रुद्रस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हे त्रिवृणक्तु परित्वे खस्य दुर्मतिर्घायोः अवस्थिरामघवद्भ्यस्तनुखवमीढवस्तोकायतनयाय मृडा मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचार पिनाकं बिभ्रदाकहि विकीर्द्रविलोहिता नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेत्योऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां ते खागुंसहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि ते खागुंसहस्रयो जने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठा दिवगुं रुद्रा उपसृताः ते खागुंसहस्रयो जने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः ते खागुंसहस्रयो जने वधन्वानि तन्मसि जे वृक्षेषु सखपिञ्जरा नीलग्रीवा विलोहिताः ते खागुंसहस्रयो जने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खागुंसहस्रयो जने वधन्वानि तन्मसि
तन्मसि जे पथां पथि रक्षय एलवृदा आयुर्युधः ते खागुंसहस्रयो जने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रेका हस्तानि खङ्गिणः ते खागुंसहस्रयो जने वधन्वानि तन्मसि जेन्ने खुविविद्यन्ति पात्रे खुपिबतो जनान् ते खागुंसहस्रयो जने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुंसश्च दिशो रुद्रापितस्थिरे ते खागुंसहस्रयो जने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्बर्खमिखवः तेभ्यो 10 प्राचीर् 10 दक्षिणा 10 प्रतीचीर् 10 10 तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विखमो जश्च नो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे खाम्बात इखवः तेभ्यो 10 प्राचीर् 10 दक्षिणा 10 प्रतीचीर् 10 तेभ्यो नमो अस्तु ते नमो वन्तु ते नो मृडयन्तु ते जन्विखमो जश्च नो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो 10 प्राचीर् 10 दक्षिणा 10 प्रतीचीर् 10 तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विखमो जश्च नो द्वेष्टितमे खाञ्जम्भे दद्मः ॐ सः ॐ भुवः ॐ भूः अथ षष्ठोऽध्यायः हरिः ॐ मा ॐ वयगुंसोमवृते तव मनस्तनखुबिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्त्राम्बिकया तञ्जुखस्व स्वाहेखते रुद्रभाग आखुस्ते पशुः अवरुद्रमधिमह्यवदेवं त्र्यम्बकं जथानो वस्य सस्करध्यथानः श्रेयसस्करध्यथानो वयवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजम् सुखं मेखाय मेखे त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धना दितो मुक्षीयमामुतः एतते रुद्र
पित्रा वसन्तेन परो मुज्वतोतिः अवतत धन्वा पिनाकावसः कृतिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं जद्देवे क्षुत्रियायुखं तन्नो अस्तु त्रियायुखं शिवो नामासिस्वधितिस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्तजाम्यायुखेनाध्याय प्रजननाय रायसपोखाय सुप्रजास्त्वाय सुविर्जाय। अथ सप्तमोऽध्यायः। हरिः ओम्। ॐ उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासवाश्चाभियुग्वा च विक्षिपाः स्वाहा। अग्निगुं हृदयेनासनिगुं हृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवं जग्ना सर्वं तस्नाभ्यामीशानम् मन्युनाम महादेवमन्तः परसप्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंहेनिकोस्याभ्याम् उग्रलोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जकृच्छर्वस्य वनिष्ठुः पशुपते पुरीतत लोमभ्य स्वाहा लोमभ्य स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदुभ्य स्वाहा मेदुभ्य स्वाहा मागुंसेभ्य स्वाहा मागुंसेभ्य स्वाहा स्नावभ्य स्वाहा स्नावभ्य स्वाहा स्थभ्य स्वाहा स्थभ्य स्वाहा मजभ्य स्वाहा मजभ्य स्वाहा ऋतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोध्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृते स्वाहा प्रायश्चित्ते स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्याय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा ध्यावा पृथिव्यागुं स्वाहा। अथ अष्टमोऽध्यायः। हरिः ओम्। ॐ वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसीतिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जग्नेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जग्नेन कल्पन्ताम्
ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे सर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जग्नेन कल्पन्ताम् ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रथिमा च मे वर्खिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जग्नेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमानं च मे सूक्तं च मे सुकृत्यं च मे जग्नेन कल्पन्ताम् ऋतं च मे मृत्यं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जग्नेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे शिरं च मे लयश्च मे जग्नेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जग्नेन कल्पन्ताम् ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृखिश्च मे तिश्च मे जैत्रं च म औद्भिद्यं च मे जग्नेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे सुश्च मे जग्नेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपथ्यं च मऋध्यं च मऋद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जग्नेन कल्पन्ताम् व्रीहयश्च मे यवाश्च मे माखाश्च मे तिलाश्च मे मुग्धाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामा काश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जग्नेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यशश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रिपु च मे जग्नेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशवश्च
व आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जग्नेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्याच मे गतिश्च मे जग्नेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जग्नेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जग्नेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जग्नेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंसुश्च मे अन्तर्जामश्च म ऐन्द्रवायवश्च मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जग्नेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निःकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जग्नेन कल्पन्ताम् सृजश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिखवणे च मे पूतभृच्च म आधवनि यशश्च मे वेदिश्च मे वरेहिश्च मे वभृतश्च मे स्वगाकारश्च मे जग्नेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे ध्योश्च मेऽङ्गुल्यः सक्वरयो दिशश्च मे जग्नेन कल्पन्ताम् वृतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठिवे बृहद्रथन्तरे जग्नेन कल्पन्ताम् एका च मे त्रिशश्च मे त्रिशश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च म एकत्रिंशश्च मे त्रियस्त्रिंशश्च मे जग्नेन कल्पन्ताम्
चतस्रश्च मेष्टौ च मेष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विगुंसतिश्च मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मे चतुर्विगुंसतिश्च मेष्टाविगुंसतिश्च मेष्टाविगुंसतिश्च मे द्वात्रिगुंसश्च मे द्वात्रिगुंसश्च मे खट्त्रिगुंसश्च मे खट्त्रिगुंसश्च मे चत्वारिगुंसश्च मे चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मेष्टाचत्वारिगुंसश्च मे जग्नेन कल्पन्ताम् त्रियाविश्च मे त्रियावि च मे द्वितीयवाट् च मे द्वितीयो हि च मे पञ्चाविश्च मे पञ्चावि च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाट् च मे तुर्जो हि च मे जग्नेन कल्पन्ताम् पष्ठवाट् च मे पष्ठो हि च म उक्षा च मे वसा च मरिखभश्च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे जग्नेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहायन मुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा वेनगुंसिन आन्त्यायनाय स्वाहान्त्याय भवनाय स्वाहा भुवनस्पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा यन्तेना मित्राय जन्ता सिजमन ऊर्जे त्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्जग्नेन कल्पतां प्राणो जग्नेन कल्पतां चक्षुर्जग्नेन कल्पतां गुंश्रोत्रं जग्नेन कल्पतां वाग्जग्नेन कल्पतां मनोजग्नेन कल्पतां आत्मा जग्नेन कल्पतां ब्रह्मजग्नेन कल्पतां ज्योतिर्जग्नेन कल्पतां गुंस्वरजग्नेन कल्पतां पृष्ठं जग्नेन कल्पतां जज्ञो जग्नेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वरदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेत् स्वाहा।